सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दशकं 11 क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्वयैर् अनेकवापि मणिमन्दिरैश्च अनुपमं तं भवतो निकेतं मुनीश्वरा प्रापुरदीतकक्ष्याः भवद्दिदृक्षून् भवनं विविक्षून् त्वास्तौ जयस्तान् विजयोऽभ्यरुन्दां तेषां सचित्ते पदमापगोपः सर्वं भवत्रे रणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशब्दौ भवदाश्रयौदौ हरिंस्मृतिर्नोस्त्विदिने मधुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्षः खगेश्वरांसार्पितचारुबाहु अनन्तयंस्तानभिराममूर्त्या प्रसाद्य कीर्भिस्तुवतो मुनीत्रा अनन्यनाथावत पार्षदौ तौ सम्भ्रमयोगेन भवैस्त्रिभिर्मामुपेतमित्यात्त कृपं न्यगादीः त्वदीयभृत्यावद काश्यपादौ सुरारिवीरा उदितौ दिदौ द्वौ सनन्त्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वकसिबुक्किलैकः परो हिरण्याक्ष इति प्रदीतः उभौ भवन्नाथमशेषलोकं रुषाण्यरुन्दां निजवासनान्तौ तयो हिरण्याक्षमहासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियांष्मां सलिले निमग्न चचारकर्वात् विनदन् कदावान् ततो जलेशान् सदृशं भवन्तं निशम्य पप्राम गवेषयंस्त्वां भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्तिरोकान् मरुदालयेश सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द हरि ओम्।